संवरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावेत् तद्वक्तारमावेत् आवेन्माम् आवेद्वक्तारम् विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ नमो वाचेया चोदिताया चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पदये नमदिषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदिभ्यो मामावृषयो मन्त्रकृतो मन्त्रपदयः परा दुर्माहमृषेन्मन्त्रकृतो मन्त्रपदेन् परादाम्बैश्वदेवीं वाचमुद्यासकं शिवापदस्ताञ्जुस्तान् देवेभ्यः शर्म मेद्यौ शर्म पृथिवे शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तमो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माहमिदमुपस्तरणमुपस्तरणमुपस्तरणं मे प्रजाये पशूनां भूयातु पस्तरणमहं प्रजाये पशूनां भूयासं प्राणापानौ मृत्योर्मापाकं प्राणापानौ मामाहासिष्ठं मधुमनिष्ये मधुजनिष्ये मधुमक्ष्यामि मधुमदिष्यामि मधुमदे देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं वा देवावन्त सौभाग्ये पितरो न मदन्त ॐ शान्ति शान्ति शान्तिः ॐ तच्छैलो आवृणेमहे वातयज्ञाय गातयज्ञपदये देवेः स्वस्तिरस्थुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातुभेषजम् शन्नोऽस्तु द्विपदेः सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शशाङ्काङ्गं नागयज्ञोपवेदिनम्
व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् कमण्डलवक्षसूत्राणाधारिणम् शूलवानिनम् ज्वलन्तम् बेङ्गलजटाशिखामध्योतधारिणम् वृषस्कन्धसमालोढम् उमादेहार्थधारिणम् अमृतेनात्मदम् शान्तम् दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तम् सुरासुरनमस्कृतम् नित्यम् दशाश्वतम् शुद्धम् ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानम् रुद्रम् मे विश्वरूपिणम् एवम् ध्यात्वा द्विजः सम्यक् ततो यतनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिम् व्याख्यास्यामः आदित एव दीर्थे स्नात्वा उदेत्य शुचिः रजतो ब्रह्मचारी शुक्रबाधादेवाभिमुखस्थित्वा आत्मनिदेवता स्थापयेत् प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाह्वो इन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु आसिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् प्रहाटे रुद्रास्तिष्ठन्तु मूर्ध्नादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायाम् वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरदशूरे तिष्ठतु पार्श्वजो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु सर्वे शृङ्गेषु सर्वा देवता यथा स्थानम् तिष्ठन्तु मागुम् रक्षन्तु ॐ अग्निर्मे वाचिश्रुतः श्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदानशृण्वन्नोतिभिः सीदसादनम् ॐ महागणपतये नमः भद्रम् गर्णेभिः शृणुयामदेवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गे सुष्ठुवागुंसस्तनोभिः विषेम देवहिदय्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो हरिष्टनेभिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ अथ गणेशाथर्वशीर्षम् व्याख्यास्यामः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धत्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् हृदम् भस्मि सत्यम् भस्मि अवत्वम् माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवालोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्व
स्वात्तात् अबाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं सहस्रशेषा पुरुषः सहस्राक्षःसहस्रपात् स भूमिं विश्वतो भित्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भोदै यच्च भव्यम् भूतामृतत्वस्येषानः यदन्नेनाधिलोहति वेदावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतन्निमे त्रिपादोऽर्थमुदयत्पुरुषः पादोऽस्येहाभवात्पुनः ततो विश्वं यद्गामत् साचनामशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्छत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वत वसन्तोहस्याधिराज्यम् ग्रीष्मयज्ञशरद्भविः सप्तास्यासन् परिधयः त्रिःसप्तसमिधकृताः देवायज्ञन्वानाः अवद्धन् पुरुषम् वशन् तैयज्ञम् बर्हिः प्रोक्षन्ने पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यायशयश्चये तस्माद्यज्ञात् सर्वहुतः संहृतम् बृहदाज्यम् अशोकस्तागस्तक्रे वायव्याने आरण्यां ग्राम्याश्रये तस्माद्यज्ञात् सर्वहुतः ऋजः सामान्यजज्ञे छन्दागुंसि जज्ञे तस्मा शम्भरुणः सन्नो भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वमेव प्रत्यक्षम् ब्रह्म वदिष्यामि ऋतम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिश्शान्तिश्शान्तिः ॐ शन्नो मित्रः शम्भरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावेत् तद्वक्तारमावेत् आवेन्मात् आवे ॐ शान्तिः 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 ॐ सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवामहे तेजस्विनामधीतमस्तु मा विद्विषावहे ॐ शान्तिः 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 त्र्यम्बकै यजामहे सुगन्धिम् पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योन्मुक्षेयमामृतात्। त्र्यम्बकैर्यजामहे सुगन्धिं पुष्टिवर्धनम्, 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 उर्वारुकमिव बन्धनान् मृत्योन्मुक्षेयमामृतात्।